योगस्ता कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध सिद्ध समो भूत्वा समत्वं योग उच्यते दूरे नैवरं कर्म बुद्धियोग धनञ्जय बुद्धौ शरणमन्विच्छ कृपणा फल हेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योग कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्ति नामयन् यदा ते मोहकलिला बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितः प्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितरित्यं प्रभाषेत किमासीतो व्रजेत किम्। श्री भगवान उवाच प्रजहाति यदा कामः सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टान् स्थितप्रज्ञश्च दुःखेष्वनुद्विग्नमनः सुखेषु विगतस्पृहः वीतरागवे क्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहस्तत्तत्प्राप्तेषु भाषं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कर्माङ्गानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषयाविनिवर्तन्ते निराहारस्य देहिनः रसवर्जनं रसोऽभ्यासः परं वर्तते यततोऽपि कौन्तेय पुरुषस्य विपच्यते इन्द्रियाणि प्रमाथीनि हरन्ति प्रसवं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे येषेन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुरुषः संगस्तेषु प्रजायते संगः संजायते कामः क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तस्तु विषयानिन्द्रियैर्चरन् आत्मवच्चैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो यासु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिर्युक्तो न चायुक्तस्य भावना न च भावयतः अशान्तः कुतः सुखम् इन्द्रियाणां विचरता यन्मनो न विधीयते तदस्य हरति प्रज्ञा वायुर्नावमिवाम्बः तस्मात् यस्य महाभावो निगृहीतानि सर्वस्य इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता ज्ञानेश्च सर्वभूतानि तस्य जागृति संयमे यस्य जागृतभूतानि सानिशा पश्यतु मुने आपूर्यमानं वचनं प्रतिष्ठत् समुद्रमापप्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स्वशान्तिमात्मनो कामकामी विहाय कामान्यः सर्वं पुमाञ्चयति निर्ममो निरहङ्कारः सशान्तिमधिगच्छति एषा ब्रह्मस्थितिः पार्थ नैनं प्राप्य विमुह्यते चित्वा स्यामन्तकालेऽपि ब्रह्म निर्माणं रक्षति। ओम तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्ययोगो नाम 3य अध्यायः।